श्री स्वामी नारायण बापा स्वामी बापा भगवते नमः। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्यैर्विविधैरुपहारकैः सम्पूजिताय भक्तोघैः सीताम्बरधराय च नामष्टोत्तरशतं चतुर्वर्गमभीप्सतां सद्यः फलप्रदं नृणां तस्य वक्ष्यामि सत्पतेः। वर्णिवेशरमणीयदर्शनम् मन्दहासरुचिराननाम्बुजम् पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। ॐ श्री स्वामिनारायण बापा स्वामी बापा भगवते नमः। श्रीकृष्णः श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदैवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला